श्री रुक्मिणी स्तवनम। ओं श्री श्री शंकर लक्ष्मी स्वयंवरह्यतां हरिलग्रचित्तां सौंदर्य सुंदरकरी करुणामृतब्धिं बिभ्रत्सुधा करकरादिकान्तकान्तिं श्री रुक्मिणीं स्वजन कल्पलतां नमामि। यत्पादपङ्कजरजः कण पवितांगः पापोऽपि शर्म लभते वृजिनाद्विमुक्तः राजेश्वरी कुटिलकुन्तलशोभितां तां श्रीरुक्मिणीं स्वजनकल्पलतां नमामि। यत्सम्प्रसादमधुर क्षणदृष्टिपातो रङ्कं करोति धनदेन समं समृद्धं तां सर्वमङ्गलकरी वरदां वरेण्यां श्रीरुक्मिणीं स्वजनकल्पलतां नमामि। पीताम्बरां कनकमौक्तिकदीप्तकाञ्चीं ताटककुण्डलपरिष्कृतकर्णपालीं काश्मीरजन्मतिलकाङ्कितभव्यबालां श्रीरुक्मिणीं स्वजनकल्पलतां नमामि। नारायणीं करसरोजधृतानुमध्यां वात्सल्यकुम्भललितोत्तमरत्रहारां सिज्जत्सुवर्णमणिनृपुरमण्डिताङ्घ्रिं श्रीरुक्मिणीं स्वजनकल्पलतां नमामि। उत्फुल्लपद्मदलचारुविलोलनेत्रां सौभाग्यदाननिपुणां सुमुखीं प्रसन्नां देवादिदेवगणपूजितपादपद्मां श्रीरुक्मिणीं स्वजनकल्पलतां नमामि। यां शारदेति कवयो गिरिजेति शैवाः वेदान्तिनो परशिवां प्रकृतिं वदन्ति तां सर्वलोकजननीं परमां दयालुं श्रीरुक्मिणीं स्वजनकल्पलतां नमामि। श्रीपाण्डुरङ्गमहिषीं दुरितापहत्रं सर्वार्थदां सुखमयीं सुमनोभिरामां भीमातटे नतजनोद्वरणाय दक्षां श्रीरुक्मिणीं स्वजनकल्पलतां नमामि। विदर्भनृपनन्दिनी कठिनविष्ठरोपस्थितां मुकुन्दददयितां शुभां कनकभूषणालङ्कृतां स्वभक्तजनतारिणीं कलिमलौघविध्वंसिनीम् अनन्तवरदायिनीम् अविरतं भजे रुक्मिणीम् इति स्वामी वरदानन्दभारती विरचितं श्रीरुक्मिणीस्तवनं सम्पूर्णम्।